जय श्री कृष्ण। मैं दीप्ति हेडा नांदेड़ गीता ओलंपियाड 2025 के लिए गीता जी का सस्वर पाठ दूसरे अध्याय का कर रही हूँ। जय श्री कृष्ण। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। कृष्णं वन्दे जगद्गुरुं। जय श्री कृष्ण। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ द्वितीयोऽध्यायः। संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कृतस्त्वाकश्मलमिदं विषमे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तिकरमर्जुन। क्लैब्यं मास्मगमहापार्थ नैत्वत्युपपद्यते क्षुद्रं हृदयदौर्बल्यं त्यक्तोत्तिष्ठ परं तप। अर्जुन उवाच कथं भीष्ममहं सङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हार्वरिसूदन। गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं वैक्षमपीह लोके हत्वार्थकामः गुरूनिहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान्। नैचैत्वदिज्ञकतरन्नो गर्यो यद्वा जयेम यदि वा नु जयेयु यानेव हत्वा न जिषीविषामा ते वस्सिता प्रमुखे धार्तराष्ट्रः कार्पण्यदोषोपहतः स्वभावा पृच्छामि त्वां धर्मसम्मूढचेता यच्छ्रेयसन्निश्चितं बृह्णि तन्मे शिष्यस्तेऽहं शाधि मां त्वां प्रपन्नम्। न हि प्रपश्यामि ममापद्नुज्ञात् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमा वसपन्नमुद्धं राज्यं सुराणामपि चाधिपत्यं। संजय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशा परं तप यस्य इति गोविन्दम् उक्त्वा तृष्णीं बभूवहं। तमुवाच ऋषिकेशा प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। श्रीभगवानुवाच अशोचान्व शोचस्त्वं प्रज्ञावादांश भासे गतासु न गतांसुश्च नानुशोचन्ति पण्डितः न त्वेवाहं जातु नासं न त्वं नेमे जनाधिपा न चैव न भविष्यामा सर्वे वयमता परम्। देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तर प्राप्ति धीरस्तत्र न मुह्यति। मात्रा स्पर्शासु कौन्तेय शीतोष्णु सुखदुःखदा आगमा पायिनो नित्या तंस्थितिक्षस्व भारत। यं हि न व्यथयन्तेन्ने पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोमृतत्वाय कल्पते नासतो विद्यते भावो नाभावो विद्यते सता उभयोरपि दृष्टोऽन्तां त्वनयोस्त्व त्वदर्शिभिः अविनाशी तु तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यस्य न कश्चित् कर्तुमर्हति अन्तवतम् इमे देहा नित्यस्पोक्ता शरीरिणा अनाशिनो प्रमेयस्य तस्माद्युधस्त्व भारत। य एनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ति न हन्यते न जायते म्रियते वा कदाचिन् नायं भूत्वा भविता वा न भूयात् अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे वेदा विनाशिनं नित्यं य एनमजमव्ययं कथं स पुरुषा पार्थ कं घातयति हन्तिकं वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णा
न्यन्याति संयाति नवानि देहि। नैनं छिन्दति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्त्याप्यो न शोषयति मारुता। अच्छेद्यो य मदाह्योऽस्यम् अक्लेद्यो शोष्य एव च नित्यः सर्वगता स्थाणु अचलोऽयं सनातनः। अव्यक्तोऽयम् चिन्त्योऽयम् अविकार्योऽयमुच्यते। तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि। अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैवं शोचितुमर्हसि। जातस्य हि ध्रुवोर्मृत्यु ध्रुवं जन्म मृतस्य च तस्मात् परिहार्येऽर्थे न त्वं शोचितुमर्हसि। अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्यैव तत्र का परिदेवना। आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद्वदति तथैव चान्या। आश्चर्यवच्चेन्मन्या शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित्। देहि नित्यवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि। स्वधर्ममपि चावेक्ष न विकम्पितुमर्हसि। धर्म्याद्धि युद्धाच्छेयो न्यत क्षत्रियस्य न विद्यते। यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतं सुखिनः क्षत्रिया पार्थ लभन्ते युद्धमीदृशम्। अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि। अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययां। सम्भावितस्य च कीर्ति मरणादति रिच्यते। भयाद्रणादुपरन्तं मन्यन्ते त्वां महारथा। येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम्। अवाच्य वादांश बहून् वदिष्यन्ति तवाहिता। निन्दन् स्वसामर्थ्यं ततो दुःखतरं नु किम्। हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम्। तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः। सुखदुःखे समे कृत्वा लाभालाभो जयायजो। ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि। एषा ते भीता सांख्ये बुद्धिर्योगे त्विमां शृणु। बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि। नेहाभिक्रमनाशोऽसि प्रत्यवायो न विद्यते। स्वल्पमप्यस्य धर्मस्य त्रायते महतो भयात्। व्यवसायात्मिका बुद्धि एकेह कुरु नन्दन। बहुशाखा यनन्ताश्च बुद्धयो व्यवसायिनां। यामिमां पुष्पितां वाचं प्रवदन्त विपश्चितः। वेदवादर्ता पार्थ नान्यदस्तीति वादिनां। कामात्मानः स्वर्गपरा जन्म कर्म फलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति। भोगैश्वर्यप्रसक्तानां तया परुतचेतसां व्यवसायात्मिका बुद्धि समाधो न विधीयते। त्रैगुण्यविषया वेदा निःस्रैर्गुण्यो भवार्जुन। निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान्। यावानर्थ उदप्पाने सर्वथा सम्प्लुतोदके तासां सर्वेषु वेदेषु ब्राह्मणस्य विजातना। कर्मण्येवाधिकारस्ते मा फलेषु कदाचन। मा कर्मफलहेतुर्भू मा ते सङ्गोत्स्वकर्मणि। योगस्य कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय। सिद्ध्यासिद्ध्यो समो भूत्वा समत्वं योग उच्यते। द्विरेण ह्यवरं कर्म बुद्धियोगान् धनञ्जय। बुद्धो शरणमन्विच्छ कृपणः फलहेतवः। बुद्धिर्युक्तो जतातीह उभे सुकृतदुष्कृते। तस्माद्योगाय युज्यस्व योगः कर्मसु कौशलं। कर्मज बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणा जन्मबन्धनविनिर्मुक्ता पदं गच्छन्त नामयम्। यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य भूतस्य च। श्रुति विप्रतिपन्ना ते यदा स्यस्यति निश्चला समाधावचला बुद्धि तदा योगमवाप्स्यसि। अर्जुन उवाच
स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव स्थितधि किं प्रभाषेत किमासीत व्रजेत किं श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थ मनोगतान् आत्मन्येवात्मना तुष्टा स्थितप्रज्ञस्तदोच्यते दुःखेष्वनु द्विग्रमणः सुखेषु विगतस्पृहा वीतरागभयक्रोधा स्थितधि मुनिरुच्यते मुनिरुच्यते। यः सर्वत्र नभिस्नेहा तत्प्राप्य शुभाशुभं नाभिनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता। यदा संहरते चायं कुर्वोऽङ्गानिव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता। विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्जं रसोप्यस्य परं दुष्टा निवर्तते। यततो ह्यपि कौन्तेय पुरुषस्य विपश्चिता इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत् मत्परः। वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता। ध्यायतो विषयान् पुंसः सङ्गस्ते शुपजायते सङ्गस्स जायन्ते कामः कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिर्नाशात् प्रणश्यति। रागदेशवियुक्तैस्तु वियक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवश्ये विधेयात्मा प्रसादमधिगच्छति। प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्याशु बुद्धिपर्यवतिष्ठते। नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयता शान्ति अशान्तस्य कृता सुखम्। इन्द्रियाणां हि चरतां यन्मयोऽनु विधीयते तदस्य हरन्ति प्रज्ञां वायुर्ना वाम्भसि तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणीन्द्रियेभ्यः तस्य प्रज्ञा प्रतिष्ठिता। या निशा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः। आपूर्यमाणं चलप्रतिष्ठं समुद्रमापा प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी। विहाय कामान्य सर्वान् पुमांश्चरति निःस्पृहा निर्ममो निरहङ्कारः स शान्तिमधिगच्छति। एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणमुच्यति। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सांख्ययोगो नाम द्वितीयोऽध्यायः। श्रीकृष्णार्पणमस्तु। हरये नमः हरये नमः हरये नमः।